ఏవీస్ వాస్కులర్ సెంటర్ మన దేశంలోనే ద బెస్ట్ వరి అమృత నైవేద్యం సమర్పయామి. ఓం ప్రాణాయ స్వాహ, పానాయ స్వాహ, వ్యానాయ స్వాహ, ఉదానాయ స్వాహ, సమానాయ స్వాహ, మధ్యే మధ్యే పానయం సమర్పయామి. అస్తో ప్రక్షాళయామి, పాద ప్రక్షాళయామి, శుద్ధ ఆజమనీయం సమర్పయామః. తాంబూలార్ధక్షతాం సమర్పయామి. భోగే పరే చ కర్పూరే నాగమల్లీధరేరుతం ముక్తాచోళసమాయుక్తం తాంబూలం ప్రదర్శతాం. హిరణ్యపాత్రం మదాపూర్ణం దదాతి ప్రియాసానేతి ఏకదా బ్రహ్మణః పహరతి ఏకదేవ యజమానః యస్తేజా దదాతి. कर्पूरमहामंगलनिरां दर्शयामि नमस्करोमि. बोल गजानन भगवान की जय, बोल गजानन भगवान की जय. एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात्. श्री महागणाधिपतये नमः. पादारविन्दयोः वेदोक्त दिव्य सुवर्ण मंत्रपुष्पं समर्पयामि. आत्मप्रदक्षिणपराधपूर्वक नमस्कारां समर्पयामि. यशदमृत्याजनामोक्यतमः क्रियादिशो नोन सम्पूर्णतां यादिशुद्ध्यो वन्दे तमुच्युतं. मंत्रहीनं क्रियाहीनं भक्तिहीनं श्रद्धाहीनं यत्पूजितं मया देव परिपूर्णं तदास्तु ते. अनया ध्यान आवाहनादि षोडशोपचार पूजा च भगवान् सर्वात्मकः एवत्वलं श्री महागणपतिदेवतार्पणमस्तु. सर्वे जनाः सुखिनो भवन्तु, लोकाः समस्ताः सुखिनो भवन्तु, समस्तमङ्गलानि भवन्तु. ओम शान्ति शान्ति शान्तिः. गणपतिगं ब्रह्मणस्पद आनशृण्वन्नोतमेस्य तथादनं श्री महागणाधिपतिं लोकपालकमावाहयामि स्थापयामि पूजयामि. महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्. लक्ष्मीमावाहयामि स्थापयामि पूजयामि. स्मरामि स्मरामि. प्रयच्छ प्रयच्छ. अलवेल मंगा पद्मावसमित्र वेंकटेश्वर स्वामी देवताये नमो नमः. आवाहयामि स्थापयामि पूजयामि. प्रणो देवी सरस्वती वाजे विरवाजनेवती सरस्वत्यै नमो नमः. महाधरतिमावाहयामि स्थापयामि पूजयामि. तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्. दक्षिणामूर्तये नमो नमः. आवाहयामि स्थापयामि पूजयामि. औपचारिक स्नानं समर्पयामि. सकलदेवताये नमो नमः. औपचारिक स्नानं समर्पयामि. कलशेष महाविष्णुमावाहयामि. इदं विष्णुचक्रमे धृतादेवतं समोढमस्य पाकं सुरे विष्णुमावाहयामि स्थापयामि पूजयामि. महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्. महालक्ष्मीमावाहयामि स्थापयामि पूजयामि. अध्येवता प्रत्ययदेवता सहित सकलदेवतमावाहयामि स्थापयामि पूजयामि. ध्यायामि ध्यानं समर्पयामि. आवाहयामि आसनं परिकल्पयामि. सुवर्णनवरत्नाकजदिंहासनं समर्पयामि. पादयोः पाड्यं हस्तयोर्घ्यम्. नारायणाय नमः. माधवाय नमः. गोविन्दाय नमः. विष्णवे नमः. मधुसूदनाय नमः. त्रिविक्रमाय नमः. वामनाय नमः. श्रीधराय नमः. ऋषिकेशाय नमः. पद्मनाभाय नमः. दामोदराय नमः. संकर्षणाय नमः. वासुदेवाय नमः. प्रद्युम्नाय नमः. अनिरुद्धाय नमः. पुरुषोत्तमाय नमः. अधोक्षदाय नमः. नारसिंहाय नमः. अच्युताय नमः. जनार्दनाय नमः. उपेन्द्राय नमः. हरये नमः. श्रीकृष्णाय नमः. श्रीवेङ्कटेशो वासुदेव प्रद्युम्नामित विक्रमः संकर्षणानिरुद्धश्च शेषाद्रिपतिरेवच जनार्दन पद्मनाभ कटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपति कृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्षो सर्वदेवस्तुतो हरिः श्रीनरसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महीभर्ता भूधर पुरुषोत्तमः चोलपुत्र प्रिय शांतो ब्रह्मादीनां वरप्रदः श्रीनिधि सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भोवन्तैकमोजगः
भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्द गोविन्दो विष्णोर्वेङ्कटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतीदं कीर्तितं यस्य विष्णोर्वदिते सुतः त्रिकालेयपटे नित्यं पापं तस्य न विद्यते राजद्वारे पटेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यदिष्टतमं लोके तत्तत् प्राप्नोत् संशयः ऐश्वर्यं राजसनवानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यपदण्डॄणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः वेङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमो देवो न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थान् साधयाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारसंवादे वेङ्कटगिरिमहात्म्ये श्रीलक्ष्मी वेङ्कटेशाय नमः नानाविधपरिमलपत्रपुष्पाक्षतनामावलिपूजां समर्पयामि हरिणीं सुवर्णरतदश्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आवह जातवेद लक्ष्मीं मनमगामिनीं यस्यां हिरण्यं विन्देयङ्गामः संवरुजानः अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवी वक्वये श्रीर्मा देवी जुजदा तां सोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां त्वामिह वक्वये श्रियं चन्द्रां प्रभासां यतता ज्वलन्तीं श्रियल्लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां ताम्रणे आदित्यवर्णे तपसोऽधि जातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य बलानि तपसानदन्तमायान्तरायाश्च बाह्या अलक्ष्मी उपहितमां देवतगः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि रास्मेऽस्मिन् कीर्तिमद्दिं ददातु मे क्षिप्तिपासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अबोधिमजमद्दिं च सर्वान्निन्नुत मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणी ईश्वरे गुं सर्वभूतानां त्वामिहो वक्वये श्रियं गोतिं वाचः सत्यमशीमहि वशोनागं रूपमन्यः समयि श्रीशयदां यदः कर्दमेन प्रजाभूतामहि सम्भवकर्दमा प्रियं भाजय मे कुले मातरं पद्ममालिनी आपर्षन्तु सिग्धानि जिक्लेतव समे गृहे निजदेवी मातरं प्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गळां पद्ममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह ताम् आवह जातवेद लक्ष्मीमनपगामिनीं हिरण्यं यस्यां हिरण्यं प्रभूतं गावो दास्याश्वानि विन्ध्येयं वरुजानः यस्य चिप्रगतो भूत्वा जुहुजा दाज्यमन्वहं पञ्चदशसञ्जात्रिकामः सततं जपेद अश्वधायी दगोदायि धनधायि महाधने धनं मे जुजदां देवी सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यं मस्तिष्वाधिकवेरदं प्रजानां भवसि माता आयुष्मन्तं करोतु मा न क्रोध न जमात्सर्यन्नलभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपे सदा वर्षन्तु देवि भावरिदिवो अभ्रस्य विद्युताः रोहन्तु सर्वबीजनवब्रह्मदिशो जैः पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मधलायताक्षी विष्णुप्रिये विष्णुमनोनुकूले तत्पादपत्वं महिसन्निधस्वा या सा पद्मासनस्था विपुलकटितटी पद्मभद्रायताक्षी गम्भीरावर्तनाभिस्तनभरणमिता शुभ्रभस्तोत्तरीया लक्ष्मीर्वेङ्गजेन्द्रैर्मणगणयुतैः स्नापिता हेमकुम्भैः नित्यं तावत्महस्ता मम सुहे सर्वमाङ्गल्ययुक्ता शुद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीलक्ष्मी वरलक्ष्मीश्च प्रसन्ना मम सर्वदा वराङ्कुशौ पाशमभीतिमुद्रां करेर्वहन्तीं कमलासनस्तां बालार्कगौडिप्रतिभां त्रिनेत्रां भजेऽहम्बां जगदीश्वरीन्दा सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये
त्र्यम्बके देवी नारायण नमोऽस्तुते महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् भवे भवेनाद भवे भवस्वमान् बहोद्भवाय नमः ॐ वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनाय नमः अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणाधिपतिर्ब्रह्मा शिवो मे अस्तु तदा शिवो वनस्पृतोपेतो गण्डाढ्यो गन्धवत्तमः आग्रेयः सर्वदेवानां धूपोऽयं प्रदुर्यता धूपमाघ्रापयामि साक्षितप्रत्यं दर्शयामि धूपदीपान्तान् दुर्पयामि नैवेद्यान् निवेदयामि या फलनीर्या आफला आपुष्पायाश्च पुष्पिणीः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद स भूमिं विश्वदा वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष हेवेदकं सर्वम् यद्भूतं यच्च भव्यं वृदामृतत्वस्य जानः यजन्मेरातिरोहति एतावानश्च महिमा ततोऽध्यायाङ्श्च पूरुषः पादश्च विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोत्तपदै पुरुषः पादस्येह भवात् पुनः ततो विश्वं जक्रामद शासनानशने अभि विराजो अधिपुरुषः पश्चात् भूमिमदो पुरः देवायज्ञमदन्वता ग्रीष्मयुग्मः शरद्दभिः त्रिसप्तसमितकृताः अभवन् पुरुषं भजो पुरुषं जातमग्रतः सात्यानुजयश्च ये